मधुमेतुमाम् ब्रह्ममेव मधुमेतुमाम् यास्ते सोम प्रजावत्सोऽभिसो अहम् दुष्वप्नहम् दुरुष्वः यास्ते सोम प्राणागस्तान् जुहोमि त्रिसुपर्णमयाचितम् ब्राह्मणाय दद्यात् ब्रह्महत्याम् वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णम् पठन्ति ते सोमम् प्राप्नुवन्ति आसहस्रात् पङ्क्तिम् कुनन्ति ॐ ब्रह्ममेधया मधुमेधया ब्रह्ममेव मधुमेधया अज्ञानो देवसवितः प्रजावत्सावीत् सौभगम् परा दुष्पप्लियगुम् सुवा विश्वानि देवसवितर्दुरितानि परासु वा यद्भद्रम् तन्महासु वा मधुवातारिता यते मधुक्षरन्ति सिन्धवः माध्वीर्नः सन्तोषधीः मधुरक्तमुतोषसि मधुमत्पार्थिवगुम् व्रजः मधद्यौरस्तु नः पिता मधुमान्नो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गामो भवन्तु नः यैमन्त्रिसुपर्णमयाचितम् ब्राह्मणाय दद्यात् भ्रूणहत्याम् वा एते घ्नन्ति ये ब्राह्मणास्त्रिसुपर्णम् पठन्ति ते सोमम् प्राप्नुवन्ति आसहस्रात् पङ्क्तिम् पुनन्ति ॐ ब्रह्ममेधवा मधुमेधवा ब्रह्ममेव मधुमेधवा ब्रह्मा देवानाम् पदवीः कवीनाम् ऋषिर्विप्राणाम् महिषो मृगाणाम् श्येनो गृध्राणागस्वधितिर्वनानागुम् सोमः पवित्रमत्येतिरेभन् हगुंसः शुचिषत्वसुरन्तरिक्षसद्धोता वेधिषदतिथिर्दुरो नसत् ऋषद्वरसद् दसद्व्योमसदव्यागोचारतजा